नमो नमः। सर्वप्रथम सर्वप्रिय हार्दिकम् अभिनन्दनम्। अद्य वयं भगवान् रामस्य जन्मदिवसः रामनवमी उत्सवं कुर्मः। रामः यः धर्मस्य सत्यस्य च मर्यादायाः अस्ति। राम मर्यादापुरुषोत्तमः, धर्मस्य च पालनकर्ताः, पतिः, आदर्शपुत्रः च राजा। दुष्टस्य जयः धर्मस्य च प्रतीकः। वयं सर्वे रामस्य आदर्शान् अनुसरणाः, सत्यस्य मार्गे चलामः, समाजे च प्रेमं सौहार्दं च प्रसारयिष्यामः। रामो विग्रहमात्रं भगवन्नारायणस्य दशसु अवतारेषु प्रथमः अवतारः। सूर्यवंश समृद्धलोयं दशरथस्य पुत्रः अस्ति। भगवान् नारायण त्रेतायुगे श्रीरामचन्द्ररूपेण अवतारं गृहीतवान्। अद्य वयं श्री जलाराम इंटरनेशनल स्कूल छात्राभ्यः रामनवमी अवसरे कृति प्रस्तुत कुर्मः। शुभ रामनवमी।